त्रिदलम् त्रिगुणाकारम् त्रिनेत्रञ्च त्रिधायुधम् त्रिजन्म पापसंहारम् एकबिल्ब्वम् शिवार्पणम् त्रिशाकै बिल्बपत्रैश्च अच्छिदै कोमलैः शुभै तव पूजाम् करिष्यामि एकबिल्ब्वम् शिवार्पणम् कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं क्षीरदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासञ्च कालभैरवदर्शनम् प्रयागे माधवम् दृष्ट्वा एकबिल्वं शिवार्पणम् இதுவா விரிவா நோ மஹேர்தௌஷியா ஏகபிலம் சிவாப்பிங்க வைவாத்தி சிலுவம் சிவாணம் அகண்டபிலுவ பத்தம் आयुधं शिवपूजनं, कृतं नाम सहस्रेण एकबिल्वं बिल्बम् शिवार्पणम् उमया सह देवेश नन्दि वाहनमेव च बस्मलेपन सर्वाङ्गम् एक बिल्बम् शिवार्पणम् सालग्रामेण यज्ञ एकबिल्वं एक बिल्वम् शिवार्पणम् दन्ति कोटिसहस्रेषु अश्वमेधशतक्रतौ कोटि कन्या महादानम् एकबिल्वम् शिवार्पणम् बिल्वाणाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोर पापसंहारम् एक बिल्वम् शिवार्पणम् सहस्रवेद पाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रत कोटीनाम् एक बिल्वम् शिवार्पणम् अन्नदान सहस्रेषु सहस्रोपनयनम् दधा अनेक जन्म पापानि एक शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पटे शिव सन्निधौ शिवलोकमवाप्नोति एक शिवार्पणम्